अभिवादये, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। तावत् विस्तृतीकृताः वार्ताः। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रभृति आरब्धे सऊदी अरबदेशस्य यात्राक्रमे रियाद नगरं सम्प्राप्तवान्। तत्र असौ GCC अर्थात् खाति सहयोग परिषदः विदेशमन्त्रिणाम् उपवेशने सहभागं कुर्यात्। खातिदेशैः सह इतोपि सम्बन्धपरिष्कृत्यर्थं चर्चासत्राणि आयोजितानि स्युः। यात्रावधौ असौ खाति सहयोग परिषदः सदस्यदेशानां विदेशमन्त्रिभिः सह द्विपक्षस्तरीयाणि उपवेशनानि अपि आचरेत् इति ध्यातव्यम्। अन्ताराष्ट्रियः साक्षरता दिवसः अद्य आचर्यमाणः। अखिले अपि विश्वे 67,19-शततमाब्दतः दिवसस्य एतस्य आयोजनं जायते। एतस्मिन् क्रमे बहुभाषिशिक्षा संवर्धनं पारस्परिकावगमनार्थम् अथ शान्त्यर्थं साक्षरता इत्येषः विषयः निर्धारितः अस्ति। तावत् राजधान्याः दिल्ल्याः विज्ञानभवने भवेत् सम्बद्धं विशेषायोजनम्। एतस्मिन् आयोजने उपराष्ट्रपतिः जगदीप धनखडः अपि सहभागं कुर्यात् इति अवधातव्यतथ्यम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः निमन्त्रणम् आलक्ष्य अबुधाबी इत्यस्य क्राउन् प्रिन्स् इति पदे अलङ्कृतः शेख खालिद बिन मोहम्मद बिन जायद अल नाह्यान् इत्येषः सेप्टेम्बर् मासस्य 9-10 दिनाङ्कयोः भारतस्य आधिकारिकयात्रां विधास्यति। तेन सह संयुक्तारबामीरात प्रशासनस्य अनेके मन्त्रिणः वाणिज्यिकप्रतिनिधिमण्डलसदस्याः च भारतम् आयास्यन्ति। अवधेयास्पदम् एव एतत् यत् भारतं संयुक्तारबामीरातदेशं च अन्तरा ऐतिहासिकः मैत्रीपूर्णः हि पारस्परिकसम्बन्धः अस्ति इति। गतवर्षेषु द्वयोः देशयोः मध्ये राजनीति, वाणिज्य, निवेश, सम्पर्क, प्रविधि, शिक्षा, संस्कृत्यादिषु क्षेत्रेषु व्यापिनी गहना च सहभागिता वर्धमाना अस्ति। तत्रत्यस्य युवराजस्य यात्रया एतया भारत संयुक्तारबामीरातदेशयोः द्विपक्षगतः सम्बन्धः इतोपि दृढः भवेत्। उदीयमानेषु नवीनेषु क्षेत्रेषु च सहभागितापराः अवसराः सृष्टाः स्युः इति सबलं सम्भाव्यते। अबुधाबी इत्यत्र क्राउन् प्रिन्स् इति पदे अलङ्कृतः शेख खालिद बिन मोहम्मद बिन जायद अल नाह्यान् इत्येषः भारतं समागत्य राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्यां सम्मेलेत्। ततः राजघाट इत्यत्र महात्मगान्धिप्रतिमाम् आश्रित्य पुष्पाञ्जलिमपि अर्पयेत्। ततः सेप्टेम्बर् मासस्य 10 दिनाङ्के असौ मुम्बईनगरे वाणिज्यिकमञ्चे भागमपि गृह्णीयात्, यत्र देशद्वयस्य वाणिज्यिकनेतारः भागं गृह्णीयुः। केन्द्रीयगृहमन्त्रिणः भाजपा इत्यस्य दलस्य वरिष्ठनेतुः च अमितशाहस्य जम्मूकाश्मीरयात्रायाः ह्यः द्वितीयः दिवसः आसीत्। असौ फलोरा इत्यत्र जनसभां सम्बोधितवान्। तेनोक्तं यत् यावत् पाकिस्तानं शान्तिस्थापनायाः दिशायां प्रयासं न करिष्यति तावत् तेन सह वार्ता अपि न भविष्यति इति। गृहमन्त्रिणा अमितशाहेन उक्तं यत् 77-300तमानुच्छेदस्य अपसारणानन्तरं जम्मूकश्मीरप्रदेशे प्रथमवारं निर्वाचनानि आयोजयिष्यन्ते। सर्वान् नागरिकाधारान् तथा अथ आरक्षणस्य अपि लाभं नागरिकाः प्राप्तवन्तः। अत्र अवसरे असौ आतङ्कवादस्य संवर्धनार्थं नेशनल कॉन्फ्रेंस इत्येतत् दलं वाक्प्रहारैः अपि अन्वितवान्। ने बहुत आतंक झेला है। कश्मीर में ऐसी सरकारें थी जो आतंकवाद के सामने आंख मूंद कर बैठी। ऐसे लोग भी है जो शांति होती थी तो यहां आकर मुख्यमंत्री बन जाते थे, और आतंकवाद होता था तो दिल्ली में जाकर कॉफी बार में कॉफी पीते थे। इन्होंने आतंकवाद को बढ़ाया। मैं आज कहना चाहता हूं, मोदी जी के 10 साल में आतंकवाद में 70% कमी लाने का काम ये भारतीय जनता पार्टी की।
नेशनल कॉन्फ्रेंस इत्येतस्य दलस्य उपाध्यक्षः जम्मूकश्मीरस्य पूर्वमुख्यमन्त्री च उमर अब्दुल्ला इत्यसौ संसदि आक्रमणापराधस्य अफजल गुरु इत्येतस्य मृत्युदण्डम् आलक्ष्य विवादास्पदं वक्तव्यं प्रदत्तवान्। तेन उक्तं यतसौ मृत्युदण्डे विश्वासं न करोति, यतः एतेन न्यायालयीया व्यवस्था संदिग्धा जायते। तेन ANI इत्येतेन वार्ताभिकरणेन सह संवादक्रमे एतद् वक्तव्यं प्रदत्तम्। अन्यानि राजनीतिकदलानि एतस्य वक्तव्यस्य भत्सनाम कुर्वन् भाजपेति दलेन उक्तं यत् एतानि दलानि परिवारवादे राजनीतिकलाभे च पूर्णरूपेण संलिप्तानि सन्ति, तेषां पार्श्वे न कथमपि स्फुटा दृष्टिः इति। उमर अब्दुल्ला जी ने शायद इसलिए ये बयान दिया है, और ये बड़ी गंभीर बात है जिस प्रकार का बयान दे रहे हैं वो, उससे ऐसा लगता है कि आतंकवादियों के खिलाफ कुछ होना ही नहीं चाहिए क्योंकि कोई फायदा मिलता ही नहीं है। वो शायद इसलिए कह रहे होंगे क्योंकि वो चुनाव एक बार हार चुके हैं। अब उनको लगता होगा कि भाई ऐसी जो लोगों की सोच है, जो एक तबका है जो बहुत रेडिकल थॉट रखता है, उनकी वोट के लिए मुझे ऐसा शायद कहना चाहिए। भाई ये अफजल गुरु के केस के बारे में इस प्रकार का बयान देना, इसको उमर अब्दुल्ला जी अब नजरअंदाज करें कि सुप्रीम कोर्ट तक बात गई, सुप्रीम कोर्ट ने सोच समझकर अंतिम निर्णय सुना है, तो आप इस सबको नजरअंदाज करके वोट के लिए ये सब कह सकते हैं। मध्य प्रदेशस्य मुख्यमंत्री डॉक्टर मोहन यादवः उज्जैनस्य दुष्कर्म घटनाम् आलक्ष्य उक्तवान् यत् राज्ये विधिव्यवस्था सुदृढा अस्ति, अतः प्रशासनम् अपराधलग्नेभ्यः निश्चितरूपेण दण्डं प्रदास्यति। तेन कथितं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे राज्यप्रशासनं सुशासनाय प्रतिबद्धमस्ति, अतः ये जनाः एतस्मिन् प्रकरणे कुत्सितां राजनीतिं कुर्वन्ति ते तावत् स्वराज्यानां सञ्चालनं सम्यक् रूपेण कुर्युः इति। ध्येयास्पदमस्ति यत् एतस्याः घटनायाः आरोपिणः आरक्षिबलेन निगडिताः। एतस्यां घटनायां यस्य चलदूरभाषयन्त्रस्य उपयोगः अभवत् तदपि प्राप्तम्। भाजपेति दलस्य प्रवक्ता शहजाद पूनावाला इत्यसौ उक्तवान् यत् ND इत्याख्या संयुतिः अर्थात् विपक्षः अपि सकलः असमानराजनीतिं करोति। तमिलनाडुराज्ये बालिकया सह या दुष्कर्म घटना सञ्जाता ताम् आलक्ष्य राहुल गान्धिं प्रियंका गान्धिं च प्रति तेन प्रश्नः उत्थापितः। तेनोक्तं यत् ND इत्येतस्याः संयुतेः ध्येयमस्ति बलात्कारिणां संरक्षणमात्रम् इति। तमिलनाडु से एक दिल को दहलाने वाली खबर सामने आई है। एक छोटी बच्ची 6ठी कक्षा की, उसके साथ बलात्कार होता है, रिपीटेडली होता है, उसके पड़ोसी के द्वारा किया जाता है, ये कंफर्म भी है। और जब माता पिता पुलिस स्टेशन पहुंचते हैं तो पुलिस स्टेशन में उनको धमकाया जाता है, बेटी को काउंसलिंग देने के बदले उसको धमकाया जाता है कि तुमने इसका नाम क्यों लिया। अपराधी को अभी तक पकड़ा नहीं गया है, अरेस्ट नहीं किया गया है, और उल्टा माता पिता को पीटने का काम किया जाता है। यही मॉडल है इंडिया अलायंस की सरकारों का, कोलकाता से लेकर चेन्नई तक, केरला से लेकर कन्नौज तक। ये बेटी को न्याय दिलाओ नहीं, बलात्कारी बचाओ, सत्य की आवाज दबाओ या सबूतों को मिटाओ, ये करने का काम करते हैं। अखिले अपि देशे गणेश चतुर्थी पर्व ह्यः महता समुल्लासेन आचरितं गतं। महाराष्ट्रस्य मुम्बै स्थिते श्री सिद्धिविनायक मन्दिरे गणपति मन्दिरे च भक्तानां सम्मर्दः दरीदृश्यते। एतस्मिन् अवसरे महाराष्ट्रस्य मुख्यमन्त्री एकनाथ शिन्देः स्वीये आधिकारिके निवासस्थाने गणपतेः पूजनम् अनुष्ठितवान्। एतदतिरिच्य तेलङ्गानाराज्यस्य मुख्यमन्त्री रेवन्त रेड्डी इत्यसौ अपि खैरताबाद स्थले गणेशपूजनकार्यक्रमे भागं गृहीतवान्। गणपतिपूजनमुद्दिश्य प्रसिद्धः सिकताशिल्पी सुदर्शन पटनायकः ओडिशाराज्यस्य पुर्याः समुद्रतटे विश्वशान्तिसन्देशेन सह 20 प्रकारकाणां फलानाम् उपयोगेन गणपतेः आकृतिं सिकतायाम् आरेख्य सर्वान् देशवासिनः वर्धापितवान्। साम्प्रतं क्रीडावार्ता। पेरिस् पैरालम्पिक् प्रतियोगितायाः अद्य अन्तिमः दिवसः अस्ति। तावत् पेरिस् पैरालम्पिक् प्रतियोगितायां भारतस्य गौरवम् अभिवर्धितवन्तः केचन क्रीडकाः ह्यः स्वदेशं प्रत्यागतवन्तः। एतेषां क्रीडकानां विमानस्थानके हार्दिकं स्वागतं जातम्। एते क्रीडकाः भविष्ये अपि तथैव प्रदर्शनाशां प्रकटितवन्तः। ज्ञातव्यमस्ति यत् भारतेन पेरिस् पैरालम्पिक् प्रतियोगितार्थम् अद्यावधिकं 84 सदस्यसंयुतं बृहत्तमं दलं प्रेषितमासीत्। अथ एतस्मिन् क्रमे भारतेन गत पैरालम्पिक् प्रतियोगितापेक्षया उत्कृष्टतरं प्रदर्शनं विधाय 7 स्वर्णपदकानि समेत्य
39 संख्याकानि पदकानि अवाप्तानि। स्लोवेनिया देशस्य ल्यूब्लियाना विश्वविद्यालयेन वैदिकं लौकिकं च संस्कृतम् इत्येतस्मिन् विषये 2 सप्ताहात्मिक्याः कार्यशालायाः सफलम् आयोजनम् अनुष्ठितं। ततः अध्यापनक्रमस्य चलच्चित्रांशमेकम् अत्र अवलोकयन्तु, यत्र संस्कृतसम्भाषणं पाठ्यमानमस्ति। अथ वैदिकमन्त्राणां पारायणव्याख्यानपरं च सत्रं रमणीय उद्याने अनुष्ठीयमानमस्ति। संस्कृते वदतु, भवती वदतु। सर्वेभ्यः जनेभ्यः नमस्कार। सर्वेभ्यः जनेभ्यः नमस्कारः। मम नाम स्टेफनी अस्ति। अहं बल्गेरिया देशस्य एकक्षुद्रे गुदेच नाम नगरे वसामि। अहं सोफिया विश्वविद्यालयस्य इण्डोलजि विभागे पठामि। अहम् अत्रैव ल्यूब्लियाना देशे अस्मि, यतोहि अहं संस्कृतं पठितुम् इच्छामि। संस्कृतवार्तालापं कृतवान् और संस्कृतवार्तालापान् कृतवन्तः। Pasa tanuvashadana narbhatishate namaho vibhati. Take it temporally. Yes, Puru many times. So she's the Purutama. So she's the one who comes up. Yes, foreseeing. Somebody is foreseeing. वार्ता समापनात् पूर्वं तावत् प्रस्तूयन्ते प्रमुखाः वार्ताः। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रभृति आरब्धे यात्राक्रमे सऊदी अरब देशस्य रियाद नगरं सम्प्राप्तवान्। तत्र असौ जीसीसी अर्थात् खाति सहयोग परिषदः विदेशमन्त्रिणाम् उपवेशने सहभागं कुर्यात्। यात्रावधौ असौ खाति सहयोग परिषदः सदस्यदेशानां विदेशमन्त्रिभिः सह आचरेत्। द्विपक्षस्तरीयाणि उपवेशनानि अपि। अन्ताराष्ट्रियः साक्षरता दिवसः अद्य आचर्यमाणः अस्ति। राजधान्याः दिल्ल्याः विज्ञानभवने भवेत् विशेषायोजनम्। आयोजने उपराष्ट्रपतिः जगदीप धनखडः अपि कुर्यात् सहभागम्। लखनऊ नगरे भवनध्वंसनात् जाता दुर्घटना। प्रायः 8 संख्याकाः जनाः मृताः। ध्वस्ते भवने बद्धान् जनान् उद्धर्तुम् आपत्प्रतीकारसाहाय्याभियानं प्रचलति। मुख्यमन्त्रिणा योगिना आदित्यनाथेन अधिकारिणः निर्दिष्टाः यत् तीव्रगत्या सम्पादितं भवेत् आपत्प्रतीकारसाहाय्याभियानम् इति। असमराज्ये जनानाम् अवैधप्रवेशम् अवरुद्धुम् अथ राज्यात् अवैधप्रवासिजनानां निष्कासनाय प्रचाल्यमानाः प्रयासाः तीव्रीभूताः। सीमाक्षेत्रीयम् अन्वेषणं वर्धितुं निर्देशाः सन्ति ख्यापिताः। मुख्यमन्त्रिणा हेमन्त बिस्व शर्मा इत्येतेन उक्तं यत् राज्ये सर्वैः नूतनाधारपत्रावेदकैः एनआरसी इत्यस्य चिटिका स्यात् प्रदेया। अथ देशे वृष्टिक्रमः अनवरतं जायते। ऋतुविज्ञानविभागेन उत्तरभारतं समेत्य मध्यप्रदेश, महाराष्ट्र, पश्चिमबङ्गाल, ओडिशा राज्येभ्यः वृष्टिपरा सञ्चेतना अस्ति प्रख्यापिता। अथ क्रीडावार्तासु पेरिस् पैरालम्पिक् प्रतियोगितायां भारतस्य भव्यं प्रदर्शनं प्रचलति। प्रतियोगितायाः अन्तिमे दिवसे अद्य पूजा ओझा इत्येषः पैराकेनोयिङ्ग् इत्येतस्याः क्रीडायाः उपान्त्यचक्रे स्पर्धेता। साम्प्रतं यावत् भारतेन 7 स्वर्णपदकानि समेत्य आहत्य 29 पदकानि विजितानि। एतेन सहैव वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।